गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कपि मुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महाकपे श्रमं मोक्षय पूजां च गृहाण कपिसत्तम प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठः तं न गौतममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयतां त्वरते कार्यकालो मे ह्यहश्च व्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरे इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव स पर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिः आशीर्भिरनिलात्मजः अथोर्ध्वं दूरमुत्पत्य हित्वा शैलमहार्णवौ पितुः पन्थानमास्थाय जगाम विमलेम्बरे ततश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बे जगाम विमलेम्बरे तद्वितीयं हनुमतः दृष्ट्वा कर्मसु दुष्करं प्रशशंसुः सुराः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टाः तत्र स्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं श्रीमान् परितोषात् सद्गद्गदम् सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम् साह्यं कृतं त्वया सौम्य विक्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति रामस्यैष हितायैव याति दाशरथेर्हरिः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि भृशं त्वया ततः प्रहर्षमगमत् विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरः शैलः बभूवावस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनूमान्नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमम् दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशम् बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमम् त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहम्
प्लवमानं हनूमन्तम् आवृत्येदमुवाचः मम भक्षः प्रतिष्ठस्त्वम् ईश्वरैर्वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः प्रहृष्टवदनः श्रीमान् सुरसां वाक्यमब्रवीत् रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता कृता भार्या रावणेन यशस्विनी तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कश्चिदेषवरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना वै नागमाता हनूमतः प्रविश्य वदनं मेद्य गन्तव्यं वानरोत्तम वर एष पुरा दत्तः मम धात्रेति सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रं येन मां विषहिष्यसे इत्युक्त्वा सुरसां क्रुद्धः दशयोजनमायतं दशयोजनविस्तारः बभूव हनुमांस्तदा तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतं चकार सुरसाप्यास्यं विंशद्योजनमायतं तद्दृष्ट्वा व्याधितं चास्यं वायुपुत्रः सुबुद्धिमान् दीर्घजिह्वं सुरसया सुघोरं नरकोपमं ससंक्षिप्यात्मनः कायं जीमूत इव मारुतः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिपत्याशु तद्वक्त्रं निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानयस्व वैदेहीं राघवेण महात्मना तत्तृतीयं हनुमतः दृष्ट्वा कर्म सुदुष्करं साधु साध्विति भूतानि प्रशशंसुस्तदा हरिं जगामाकाशमाविश्य वेदेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैः ऐरावतनिषेविते सिंहकुञ्जरशार्दूल पतघोरगवाहनैः विमानैः सम्पदद्भिश्च विमलैः समलङ्कृते वज्राशनिसमाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलङ्कृते वहता हव्यमत्यर्थं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्क
तारागणविभूषिते महर्षिगणगन्धर्व नागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैः विद्याधरगणैर्वरैः जगामवायुमार्गे च गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा कालागरुसवर्णानि रक्तपीतसितानि च कपिना कृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवा भाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजेम्बरं निरालम्बं लम्बपक्ष इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं हि मे महत्सत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्ततः कपिः ददर्श स महत्सत्त्वम् उत्थितं लवणाम्भसः तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननम् कपिराजेन कथितं सत्त्वमद्भुतदर्शनम् छायाग्राहि महावीर्यं तदिदं नात्र संशयः सतां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालान्तरसन्निभं घनराजीव गर्जन्ती वानरं समभिद्रवत् सददर्श ततस्तस्याः विवृतं सुमहन्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्या विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निपपात महाबलः आस्येतस्या निमज्जन्तं ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैः मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य हि स कपिप्रवरो वेगात् ववृधे पुनरात्मवान् कृतकृत्सा हनुमता पपात विधुराम्भसि स्वयंभुवैव हनुमान् सृष्टस्तस्या विनाशने तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी तमूचुः प्लवगोत्तमम् भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतं साधयार्थमभिप्रेतम् अरिष्टं प्लवतां वर
यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्धृतिर्मतिर्दाक्ष्यं सकर्मसु न सीदति स तैः सम्भावितः पूज्यैः प्रतिपन्नप्रयोजनः जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्तभूयिष्ठपारस्तु सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वनराजिं ददर्श सः ददर्श च पतन्नेव विविधद्रुमभूषितं द्वीपं शाखामृगश्रेष्ठः मलयोपवनानि च सागरं सागरानूपं सागरानूपजाण्ड्रुमान् सागरस्य च पत्नीनां मुखान्यपि विलोकयन् समहामेघसङ्काशं समीक्ष्यात्मानमात्मवान् निरुन्धन्तमिवाकाशं चकारमतिमान्मतिं कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युः इति मेने महाकपिः ततः शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमतिसंक्षिप्य हनूमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः स चारुनानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यं प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततः सलम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाद्रिकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिराजमूर्ध्नि कपिस्तु तस्मिन् निपपातपर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधिस्तदा ददर्श लङ्कामरावतीमिव। इति श्रीमद् रामायणे सुन्दरकाण्डे प्रथमः सर्गः।